ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याम् अष्टादशः पाठः। अष्टादशः अकारान्तः पुल्लिङ्गः, अष्टादश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनम्। अष्टादशः विशेषणं, पाठः विशेष्यः। अष्ट च दश च अष्टादश, अष्टादशानां पूरणः अष्टादशः। 18वां पाठ। सिंहमूषकयोः, सिंहमूषकयोः अकारान्तः पुल्लिङ्गः, सिंहमूषकशब्दः षष्ठी विभक्तिः द्विवचनम्। हिनस्तीति सिंहः, मुष्णातीति मूषकः। सिंहश्च मूषकश्च सिंहमूषकौ, तयोः सिंहमूषकयोः। शेर और चूहे की कथा। कस्मिंश्चित् अरण्ये वसति स्म कोऽपि सिंहः। कस्मिंश्चित् अव्ययः अरण्ये, अकारान्तः नपुंसकलिङ्ग अरण्य शब्दः सप्तमी विभक्तिः एकवचनं। वसति, वसनिवासे धातुः लट्लकार प्रथमपुरुषः एकवचनं। स्म अव्ययः, कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः। सिंहः अकारान्तः पुल्लिङ्गः, सिंह शब्दः प्रथमा विभक्तिः एकवचनं। कस्मिंश्चित् विशेषणम् अरण्ये विशेष्यः, कः विशेषणं सिंहः विशेष्यः। किसी जंगल में एक सिंह रहता था। पर्वतस्य गुहायां सः दिवा अस्वपत्, रात्रौ च वने इतस्ततः परिभ्रमन् पशून् अभक्षयत्। पर्वतस्य अकारान्तः पुल्लिङ्गः, पर्वतशब्दः षष्ठी विभक्तिः एकवचनं। गुहायाम् आकारान्तः स्त्रीलिङ्गः, गुहाशब्दः सप्तमी विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। दिवा अव्ययः। अस्वपत् ईष्वपशये धातुः लङ्लकार प्रथमपुरुषः एकवचनं। रात्रौ इकारान्तः स्त्रीलिङ्गः, रात्रिशब्दः सप्तमी विभक्तिः एकवचनं। च अव्ययः। वने अकारान्तः नपुंसकलिङ्ग वनशब्दः सप्तमी विभक्तिः एकवचनं। इतस्ततः अव्ययः। परिभ्रमन् तकारान्तः पुल्लिङ्गः, परिभ्रमत् शब्दः प्रथमा विभक्तिः एकवचनं। पशून् उकारान्तः पुल्लिङ्गः, पशुशब्दः द्वितीया विभक्तिः बहुवचनं। अभक्षयत् भक्ष अदने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। वह दिन में पर्वत की गुहा में सोया और रात्रि में वन में इधर उधर घूमता हुआ पशुओं को खाया। कदाचित् प्रभूतमाहारं कृत्वा अयं सिंहः कस्यचित् वृक्षस्य छायायां सुखेन अस्वपत्। कदाचित् अव्ययः। प्रभूतम् अकारान्तः पुल्लिङ्गः, प्रभूतशब्दः द्वितीया विभक्तिः एकवचनं। आहारम् अकारान्तः पुल्लिङ्गः, आहारशब्दः द्वितीया विभक्तिः एकवचनं। कृत्वा अव्ययः। अयं सर्वनामपुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं। सिंहः अकारान्तः पुल्लिङ्गः, सिंहशब्दः प्रथमा विभक्तिः एकवचनं। कस्यचित् अव्ययः। वृक्षस्य अकारान्तः पुल्लिङ्गः, वृक्षशब्दः षष्ठी विभक्तिः एकवचनं। छायायाम् आकारान्तः स्त्रीलिङ्गः, छायाशब्दः सप्तमी विभक्तिः एकवचनं। सुखेन अकारान्तः नपुंसकलिङ्ग, सुखशब्दः तृतीया विभक्तिः एकवचनं। अस्वपत् ईष्वपशये धातुः लङ्लकार प्रथमपुरुषः एकवचनं। प्रभूतं विशेषणम्, आहारं विशेष्यः। अयं विशेषणं सिंहः विशेष्यः। कस्यचित् विशेषणं वृक्षस्य विशेष्यः। यह सिंह किसी समय पर्याप्त आहार, पर्याप्त भोजन करके किसी वृक्ष के नीचे सुखपूर्वक सोया। ततः बहवः मूषकाः बिलात् निर्गत्य सानन्दं सिंहस्य शरीरे अनृत्यन् इतस्ततः। ततः अव्ययः। बहवः उकारान्तः पुल्लिङ्गः, बहुशब्दः प्रथमा विभक्तिः बहुवचनं। मूषकाः अकारान्तः पुल्लिङ्गः, मूषकशब्दः प्रथमा विभक्तिः बहुवचनं। बिलात्
अकारान्तः नपुंसकलिंग बिल शब्दः पंचमी विभक्ति एकवचनं निर्गत्य अव्ययः सानन्दम् अव्ययः सिंहस्य अकारान्तः पुल्लिंगः सिंह शब्दः षष्ठी विभक्ति एकवचनं शरीरे अकारान्तः नपुंसकलिंग शरीर शब्दः सप्तमी विभक्ति एकवचनं अनृत्यन् नृति गात्र विक्षेपे धातुः लङ् लकार प्रथम पुरुषः बहुवचनं इतस्ततः अव्ययः। बहवः विशेषणं मूषकाः विशेष्यः। आनन्देन सह सानन्दम् शीर्यते रोगादिना यत् तत् शरीरं तस्मिन् शरीरे। फिर बहुत सारे चूहे बिल से निकल करके सिंह के शरीर पर आनंद पूर्वक इधर उधर नाचे। तेन पीडितः सिंहः प्रबुद्धः अभवत्। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं पीडितः अकारान्तः पुल्लिंगः पीडित शब्दः प्रथमा विभक्तिः एकवचनं सिंहः अकारान्तः पुल्लिंगः सिंह शब्दः प्रथमा विभक्तिः एकवचनं प्रबुद्धः अकारान्तः पुल्लिंगः प्रबुद्ध शब्दः प्रथमा विभक्तिः एकवचनं अभवत् भूसत्तायां धातुः लङ् लकार प्रथम पुरुषः एकवचनं। पीडितः विशेषणं प्रबुद्धः विशेषणं सिंहः विशेष्यः। उससे पीड़ित सिंह जागा। तम प्रबुद्धं दृष्ट्वा पलायन्त सर्वे मूषकाः बिलम्। तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं प्रबुद्धम् अकारान्तः पुल्लिंगः प्रबुद्ध शब्दः द्वितीया विभक्तिः एकवचनं दृष्ट्वा अव्ययः पलायन्त परापूर्वक अयगतौ धातुः लङ् लकार प्रथम पुरुषः बहुवचनं सर्वे सर्वनाम पुल्लिंग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं मूषकाः अकारान्तः पुल्लिंगः मूषक शब्दः प्रथमा विभक्तिः बहुवचनं बिलम् अकारान्तः नपुंसकलिंग बिल शब्दः द्वितीया विभक्तिः एकवचनं। सर्वे विशेषणं मूषकाः विशेष्यः। उसको जागा हुआ देखकर सारे चूहे बिल को भागे। तेषां कमपि मूषकम् अगृह्णात् सिंहः करतलेन। तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं कम सर्वनाम पुल्लिंग किम शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः मूषकम् अकारान्तः पुल्लिंगः मूषक शब्दः द्वितीया विभक्तिः एकवचनम् अगृह्णात् ग्रह उपादाने धातुः लङ् लकार प्रथम पुरुषः एकवचनं सिंहः अकारान्तः पुल्लिंगः सिंह शब्दः प्रथमा विभक्तिः एकवचनं करतलेन अकारान्तः नपुंसकलिंग करतल शब्दः तृतीया विभक्तिः एकवचनं। कम विशेषणम मूषकम विशेष्यः। उनमें से किसी चूहे को शेर ने हथेली से पकड़ा। तदा सह मूषकः आर्तस्वरेण अवदत् भो महाराज त्वं किल पशूनां राजा। तदा अव्ययः सह सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं मूषकः अकारान्तः पुल्लिंगः मूषक शब्दः प्रथमा विभक्तिः एकवचनं आर्तस्वरेण अकारान्तः पुल्लिंगः आर्तस्वर शब्दः तृतीया विभक्तिः एकवचनम् अवदत्। वदव्यक्तायां वाचि धातुः लङ् लकार प्रथम पुरुषः एकवचनं भो अव्ययः महाराज अकारान्तः पुल्लिंगः महाराज शब्दः संबोधन एकवचनं त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं किल अव्ययः पशूनाम् उकारान्तः पुल्लिंगः पशु शब्दः षष्ठी विभक्तिः बहुवचनं राजा नकारान्तः पुल्लिंगः राजन् शब्दः प्रथमा विभक्तिः एकवचनम्। सह विशेषणं मूषकः विशेष्यः। तब उस चूहे ने दुखी स्वर से कहा, हे महाराज तुम तो पशुओं के राजा हो। प्रसिद्धः तव पराक्रमः। प्रसिद्धः अकारान्तः पुल्लिंगः प्रसिद्ध शब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं पराक्रमः अकारान्तः पुल्लिंगः पराक्रम शब्दः प्रथमा विभक्तिः एकवचनं प्रसिद्धः विशेषणं पराक्रमः विशेष्यः। तेरा पराक्रम प्रसिद्ध है।
अहं तु क्षुद्रः जन्तुः। अहं सर्वनाम अस्मद् शब्दः प्रथमाविभक्तिः एकवचनं तु अव्ययः क्षुद्रः अकारान्तः पुल्लिङ्गः क्षुद्रशब्दः प्रथमाविभक्तिः एकवचनं जन्तुः उकारान्तः पुल्लिङ्गः जन्तुशब्दः प्रथमाविभक्तिः एकवचनं क्षुद्रः विशेषणं जन्तुः विशेष्यः। मैं तो क्षुद्र जन्तु हूँ। मम अपराधं तावत् क्षमस्व। मम सर्वनाम अस्मद् शब्दः षष्ठी विभक्तिः एकवचनम् अपराधम् अकारान्तः पुल्लिङ्गः अपराधशब्दः द्वितीया विभक्तिः एकवचनं तावत् अव्ययः क्षमस्व क्षमोष् सहने धातुः लोट् लकार मध्यमपुरुषः एकवचनं। तो मेरे अपराध को क्षमा करो। मां मा जहि मां सर्वनाम अस्मद् शब्दः द्वितीया विभक्तिः एकवचनं मा अव्ययः जहि हन हिंसा गत्योः धातुः लोट् लकार मध्यमपुरुषः एकवचनं। मुझे मत मारो। मयि दयां कुरु। मयि सर्वनाम अस्मद् शब्दः सप्तमी विभक्तिः एकवचनं दयाम् आकारान्तः स्त्रीलिङ्गः दया शब्दः द्वितीया विभक्तिः एकवचनं कुरु डुक्रियकरणे धातुः लोट् लकार मध्यमपुरुषः एकवचनं। मुझ पर दया करो। कदाचिदहं करिष्यामि तव साहाय्यम् इति। कदाचित् अव्ययः अहं सर्वनाम अस्मद् शब्दः प्रथमाविभक्तिः एकवचनं करिष्यामि डुक्रियकरणे धातुः लृट् लकार उत्तमपुरुषः एकवचनं तव सर्वनाम युष्मद् शब्दः षष्ठी विभक्तिः एकवचनं साहाय्यम् अकारान्तः नपुंसकलिङ्ग साहाय्य शब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। सहायस्य भावः कर्म वा साहाय्यम् तत् साहाय्यम्। मैं कभी तेरी सहायता करूंगा ऐसा। एतद् तस्य आर्तवचनं श्रुत्वा सिंहः तम् अमुञ्चत्। एतद् सर्वनाम नपुंसकलिङ्ग एतद् शब्दः द्वितीया विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं आर्तवचनम् अकारान्तः नपुंसकलिङ्ग आर्तवचन शब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः सिंहः अकारान्तः पुल्लिङ्गः सिंह शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम् अमुञ्चत् मुचलरि मोचने धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। उसके इस दुखी वचन को सुनकर सिंह ने उसको छोड़ा। गच्छता कालेन कश्चित् व्याधः तस्मिन्नेव वृक्षे जालम् अबध्नात्। गच्छता तकारान्तः पुल्लिङ्गः गच्छत् शब्दः तृतीया विभक्तिः एकवचनं कालेन अकारान्तः पुल्लिङ्गः कालशब्दः तृतीया विभक्तिः एकवचनं कश्चित् अव्ययः व्याधः अकारान्तः पुल्लिङ्गः व्याधशब्दः प्रथमा विभक्तिः एकवचनं तस्मिन् सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनम् एव अव्ययः वृक्षे अकारान्तः पुल्लिङ्गः वृक्षशब्दः सप्तमी विभक्तिः एकवचनं जालम् अकारान्तः पुल्लिङ्गः जालशब्दः द्वितीया विभक्तिः एकवचनम् अबध्नात् बधबन्धने धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। गच्छता विशेषणं कालेन विशेष्यः कश्चित् विशेषणं व्याधः विशेष्यः तस्मिन् विशेषणं वृक्षे विशेष्यः। कुछ समय पश्चात एक शिकारी उसी वृक्ष पर जाल को बांधा। तस्मिन् जाले पतितः सः सिंहः। तस्मिन् सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनं जाले अकारान्तः पुल्लिङ्गः जालशब्दः सप्तमी विभक्तिः एकवचनं पतितः अकारान्तः पुल्लिङ्गः पतितशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं सिंहः अकारान्तः पुल्लिङ्गः सिंहशब्दः सप्तमी विभक्तिः प्रथमा विभक्तिः एकवचनं तस्मिन् विशेषणं जाले विशेष्यः सः विशेषणं सिंहः विशेष्यः। वह सिंह उस जाल में गिर गया। तदा बहिः गन्तुम् असमर्थः सः उच्चैः आक्रोशत्। तदा अव्ययः बहिः अव्ययः
गन्तुम् अव्ययः असमर्थः अकारान्तः पुल्लिङ्गः असमर्थशब्दः प्रथमाविभक्तिः एकवचनं सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमाविभक्तिः एकवचनम् उच्चैः अव्ययः आक्रोशत् कृश आह्वाने रोदने च धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। तब वह बाहर जाने में असमर्थ ऊंचा पुकारा। तस्य आक्रोशम अश्रिनोत् सह मूषकः। तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनम् आक्रोशम् अकारान्तः पुल्लिङ्गः आक्रोशशब्दः द्वितीया विभक्तिः एकवचनम् अश्रिनोत् श्रुश्रवणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं मूषकः अकारान्तः पुल्लिङ्गः मूषकशब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं मूषकः विशेष्यः। वह चूहा उसके पुकार को सुना। शीघ्रं सिंहस्य समीपं गत्वा सः अवदत्। शीघ्रं अकारान्तः नपुंसकलिङ्ग शीघ्र शब्दः प्रथमा विभक्तिः एकवचनं सिंहस्य अकारान्तः पुल्लिङ्गः सिंह शब्दः षष्ठी विभक्तिः एकवचनं समीपम् अकारान्तः नपुंसकलिङ्ग समीप शब्दः द्वितीया विभक्तिः एकवचनं गत्वा अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम् अवदत्। वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। वह शीघ्र सिंह के समीप में गया, सिंह के समीप जाकर बोला। भो महाराज अलम भयेन भो अव्ययः महाराज अकारान्तः पुल्लिङ्गः महाराज शब्दः संबोधन एकवचनम् अलम अव्ययः भयेन अकारान्तः पुल्लिङ्गः भय शब्दः तृतीया विभक्तिः एकवचनम्। हे महाराज अब मत डरो। एषः अहं तव दासः। एषः सर्वनामपुल्लिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं दासः अकारान्तः पुल्लिङ्गः दासशब्दः प्रथमा विभक्तिः एकवचनम्। एषः विशेषणं दासः विशेष्यः। यह मैं तेरा दास। अहं त्वां मोचयामि अस्मात् जालात् इति। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं त्वां सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः एकवचनं मोचयामि मुचुलरि मोचने धातुः लट्लकार उत्तमपुरुषः एकवचनम् अस्मात् सर्वनाम पुल्लिङ्ग इदं शब्दः पंचमी विभक्तिः एकवचनं जालात् अकारान्तः पुल्लिङ्गः जालशब्दः पंचमी विभक्तिः एकवचनम् इति अव्ययः। मैं तुझे इस जाल से छुड़ाता हूं। ऐसा अकृन्तच्च सत्वरम तज्जालम दन्तैः। अकृन्तत् कृति छेदने धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः सत्वरम अकारान्तः नपुंसकलिङ्ग सत्वर शब्दः प्रथमा विभक्तिः एकवचनं तद् सर्वनाम नपुंसकलिङ्ग तद् शब्दः द्वितीया विभक्तिः एकवचनं जालम् अकारान्तः नपुंसकलिङ्ग जाल शब्दः द्वितीया विभक्तिः एकवचनं दन्तैः अकारान्तः पुल्लिङ्गः दन्तशब्दः तृतीया विभक्तिः बहुवचनम्। और उस जाल को दांतों के द्वारा शीघ्र काटा। ततः उदपतत् सिंहः तस्मात् जालात् अवदच्च। ततः अव्ययः उदपतत् उत्पूर्वक पत्लरि गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं सिंहः अकारान्तः पुल्लिङ्गः सिंह शब्दः प्रथमा विभक्तिः एकवचनं तस्मात् सर्वनाम नपुंसकलिङ्ग तत्शब्दः पंचमी विभक्तिः एकवचनं जालात् अकारान्तः नपुंसकलिङ्ग जालशब्दः पंचमी विभक्तिः एकवचनम् अवदत्। वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः। उसके बाद सिंह उस जाल से बाहर निकला और बोला अहो कृतज्ञता मम मित्रस्य इति। अहो अव्ययः कृतज्ञता आकारान्तः स्त्रीलिङ्गः कृतज्ञता शब्दः प्रथमा विभक्तिः एकवचनं मम सर्वनाम अस्मद् शब्दः षष्ठी विभक्तिः एकवचनं मित्रस्य अकारान्तः नपुंसकलिङ्ग मित्रशब्दः षष्ठी विभक्तिः एकवचनम् इति अव्ययः।
कृतं ज्ञानाति इति कृतज्ञः, तस्य भावः कृतज्ञता। अहो मेरे मित्र की कृतज्ञता, ऐसा। सिंहोरन्यं चरति गहनं यो मृगेन्द्रः स्वराज्ये गर्जन्नुच्चैर्वनचरपशून् भीषयत्यात्मशक्त्या ग्रीवाच्छन्ना चमरसदृशैः केसरैरस्य घोरा तीक्ष्णा दंष्ट्रा निशितनखरा एव शस्त्राणि तस्य। सिंह अकारान्तः पुल्लिङ्गः, सिंह शब्दः प्रथमा विभक्तिः एकवचनम्। अरण्यम् अकारान्तः नपुंसकलिङ्ग, अरण्य शब्दः द्वितीया विभक्तिः एकवचनं। चरति चरगति भक्षणयोः धातुः लट् लकार प्रथमपुरुषः एकवचनं। गहनम् अकारान्तः नपुंसकलिङ्ग, गहन शब्दः द्वितीया विभक्तिः एकवचनं। यः सर्वनाम पुल्लिङ्ग, यत् शब्दः प्रथमा विभक्तिः एकवचनं। मृगेन्द्रः अकारान्तः पुल्लिङ्गः, मृगेन्द्र शब्दः प्रथमा विभक्तिः एकवचनं। स्वराज्ये अकारान्तः नपुंसकलिङ्ग, स्वराज्य शब्दः सप्तमी विभक्तिः एकवचनं। गर्जन् तकारान्तः पुल्लिङ्गः, गर्जत् शब्दः प्रथमा विभक्तिः एकवचनं। उच्चैः अव्ययः वनचरपशून् उकारान्तः पुल्लिङ्गः, वनचरपशु शब्दः द्वितीया विभक्तिः बहुवचनं। भीषयति ईभिः भये धातुः लट् लकार प्रथमपुरुषः एकवचनम्। आत्मशक्त्या इकारान्तः स्त्रीलिङ्गः, आत्मशक्ति शब्दः तृतीया विभक्तिः एकवचनं। ग्रीवा आकारान्तः स्त्रीलिङ्गः, ग्रीवा शब्दः प्रथमा विभक्तिः एकवचनम्। आच्छन्ना आकारान्तः स्त्रीलिङ्गः, आच्छन्ना शब्दः प्रथमा विभक्तिः एकवचनं। चमरसदृशैः अकारान्तः पुल्लिङ्गः, चमरसदृश शब्दः तृतीया विभक्तिः बहुवचनं। केसरैः अकारान्तः पुल्लिङ्गः, केसर शब्दः तृतीया विभक्तिः बहुवचनम्। अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। घोरा आकारान्तः स्त्रीलिङ्गः, घोरा शब्दः प्रथमा विभक्तिः एकवचनं। तीक्ष्णाः अकारान्तः पुल्लिङ्गः, तीक्ष्ण शब्दः प्रथमा विभक्तिः बहुवचनं। दंष्ट्राः अकारान्तः पुल्लिङ्गः, दंष्ट्र शब्दः प्रथमा विभक्तिः बहुवचनं। निशितनखराः अकारान्तः पुल्लिङ्गः, निशितनखर शब्दः प्रथमा विभक्तिः बहुवचनम्। एव अव्ययः शस्त्राणि अकारान्तः नपुंसकलिङ्ग, शस्त्र शब्दः प्रथमा विभक्तिः बहुवचनं। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनम्। गहनं विशेषणम्, अरण्यं विशेष्यः। आच्छन्ना घोरा विशेषणे, ग्रीवा विशेष्यः। चमरसदृशैः विशेषणं, केसरैः विशेष्यः। तीक्ष्णा विशेषणं, दंष्ट्रा विशेष्यः। मृगाणाम् इन्द्रः मृगेन्द्रः। स्वस्य राज्यं स्वराज्यं, तस्मिन् स्वराज्ये। वने चरतीति वनचरः। वनचरश्चासो पशुश्च वनचरपशुः, तान् वनचरपशून्। आत्मनः शक्तिः आत्मशक्तिः, तया आत्मशक्त्या। चमरेण सदृशः चमरसदृशः, तैः चमरसदृशैः। निशितः नखरः निशितनखरः, ते निशितनखराः। सिंह घने जंगल में विचरण करता है, जो अपने राज्य में पशुओं का स्वामी है। अपनी शक्ति से ऊंचा गर्जना करता हुआ वन में विचरण करने वाले पशुओं को डराता है, और इसकी भयंकर गर्दन पंखे के सदृश बालों से ढका हुआ है। पंखे के सदृश बालों से ढका हुआ है, और तीखे दांत और पैने नाखून ही उसके शस्त्र हैं। कस्तूरी जायते कस्मात् को हन्ति कर्णां शतं, किं कुर्यात् कातरो युद्धे मृगात् सिंहः पलायनम्। कस्तूरी ईकारान्तः स्त्रीलिङ्गः, कस्तूरी शब्दः प्रथमा विभक्तिः एकवचनं। जायते जनी प्रादुर्भावे धातुः लट् लकार प्रथमपुरुषः एकवचनं। कस्मात् सर्वनाम पुल्लिंग किं शब्दः पंचमी विभक्तिः एकवचनं। कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनं। हन्ति हन हिंसागत्योः धातुः लट् लकार प्रथमपुरुषः बहुवचनं। कर्णाम् इन्नन्त पुल्लिंग कर्ण शब्दः षष्ठी विभक्तिः बहुवचनं। शतम् अकारान्तः नपुंसकलिंग शत शब्दः द्वितीया विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिंग किं शब्दः द्वितीया विभक्तिः एकवचनं। कुर्यात् डुक्रिय करणे धातुः विधिलिंग लकारः प्रथम पुरुषः
एकवचनं कातरः अकारान्तः पुल्लिङ्गः कातरशब्दः प्रथमा विभक्तिः एकवचनं युद्धे अकारान्तः पुल्लिङ्गः युद्धशब्दः सप्तमी विभक्तिः एकवचनं मृगात् अकारान्तः पुल्लिङ्गः मृगशब्दः पञ्चमी विभक्तिः एकवचनं सिंहः अकारान्तः पुल्लिङ्गः सिंहशब्दः प्रथमा विभक्तिः एकवचनं पलायनम् अकारान्तः नपुंसकलिङ्गपलायनशब्दः द्वितीया विभक्तिः एकवचनम्। उत्तराणि अस्मिन् श्लोके एव वर्तन्ते। कस्तूरी कस्मात् जायते? मृगात्। करिणां शतं कः हन्ति? सिंहः। कातरः युद्धे किं कुर्यात्? पलायनम्। कस्तूरी किससे उत्पन्न होता है? हिरण से। 100 हाथियों को कौन मारता है? शेर। कायर को युद्ध में क्या करना चाहिए? पलायन। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। उद्यमेन अकारान्तः पुल्लिङ्गः उद्यमशब्दः तृतीया विभक्तिः एकवचनं हि अव्ययः सिद्ध्यन्ति सिधु सम्राद्धौ धातुः लट्लकार प्रथमपुरुषः बहुवचनं कार्याणि अकारान्तः नपुंसकलिङ्ग कार्यशब्दः प्रथमा विभक्तिः बहुवचनं न अव्ययः मनोरथैः अकारान्तः पुल्लिङ्गः मनोरथशब्दः तृतीया विभक्तिः बहुवचनं न अव्ययः हि अव्ययः सुप्तस्य अकारान्तः पुल्लिङ्गः सुप्तशब्दः षष्ठी विभक्तिः एकवचनं सिंहस्य अकारान्तः पुल्लिङ्गः सिंहशब्दः षष्ठी विभक्तिः एकवचनं प्रविशन्ति प्रपूर्वक विषप्रवेशने धातुः लट्लकार प्रथमपुरुषः बहुवचनं मुखे अकारान्तः नपुंसकलिङ्ग मुखशब्दः सप्तमी विभक्तिः एकवचनं मृगाः अकारान्तः पुल्लिङ्गः मृगशब्दः प्रथमा विभक्तिः बहुवचनं। मन एव रथो अत्र इति मनोरथः तैः मनोरथैः। कार्याणि उद्यमेन हि सिद्ध्यन्ति मनोरथैः न। सुप्तस्य सिंहस्य मुखे मृगाः न प्रविशन्ति। कार्य पुरुषार्थ से ही सिद्ध होते हैं, मनोरथों से नहीं। सोए हुए सिंह के मुख में हिरण प्रवेश नहीं करते हैं। इति अष्टादश